अभिवादयेहं संजय दत्त सति अत्र भवतां भवतीनाञ्च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः प्रधानमंत्री श्री नरेन्द्र मोदी अद्य वियतनाम यात्रार्थं प्रस्थास्यति प्रधानमंत्री तत्रत्य शीर्ष नेतृत्वेन सह वार्ताः संपाद्य चीनदेशस्य ग्वांझू नगरे समायोजयिष्यमाणे G20 शिखर सम्मेलने उपस्थितो भविष्यति यत्रासौ चीनदेशस्य राष्ट्रपतिना सह द्विपक्षीय वार्तां पुनश्च वृक्ष नेतृभिः सह उपवेशनं विधास्यति चेन्नई नगरे समायोजितं क्षेत्रीय संपादक सम्मेलनं संबोधयन् केन्द्रीय मंत्री रविशंकर प्रसाद अवादीत् यत् भारतं सूचना प्रौद्योगिकी क्षेत्रे इतोपि समुन्नतं विधास्यते यत्र ग्रामीण क्षेत्राणि यावत् प्राशासनिक सूचनाः सुलभतया प्रसार्यमाणाः भविष्यन्ति अत्रैव केन्द्रीय सूचना प्रसारण मंत्री वेंकैया नायडूः सामाजिक संचार तंत्रस्य एधमानं प्रभावं संकेतयन् अभाणीत् यत् अत्र सत्यतरेण तथ्यपूर्णेन च समाचार संचारेण यथासंभवं भाव्यम् राष्ट्रीय स्वयंसेवक संघं विरुध्य महात्मा गांधी हत्या संबंधिनः आपत्तिपूर्ण वक्तव्यस्य अनुगुणं मानहानि अभियोगं अभिलक्ष्य कांग्रेस दलोपाध्यक्षः राहुल गांधी महाराष्ट्रस्य भिवंडी न्यायालये समुपस्थितः स्यात् तस्य स्वीय वक्तव्यस्य पुनरपि स्वीकार कारणात् उच्चतम न्यायालयेन निर्णयोयं श्रावितः गृहमन्त्रालयस्य चत्वारः अधिकारिणः जाकिर नायकस्य प्रशासनेतर संघटनाय नूतनानुज्ञापत्र परिख्यापन कारणात् निलंबिताः अवधेयमिदं यत् प्रकरणमिदं इस्लामिक अनुसंधान संघटनेन सह संप्रक्तं वर्तते संप्रति द्रुतवार्ताः भारतेन पुनरपि पाकिस्तानं भर्त्सयता उक्तं यत् संयुक्तराष्ट्रमुद्देश्य यावन्त्यपि प्रार्थनापत्राणि एतेन प्रेष्यन्ते नहि तानि वास्तविकसमस्यास्वरूपं परिवर्तयेयुः यतः काश्मीरप्रदेशः भारतस्याभिन्नमेवाङ्गम् केन्द्रीय मन्त्री नितिन गडकरी समसूचयत् यत् राष्ट्रस्य महत्वपूर्णायाः सागरमाला परियोजनायाः अन्तर्गतं 370,000+ परियोजनाः विशेषेण चिताः सन्ति केन्द्रीय गृह राज्य मंत्री किरेन रिजिजू स्तावद राहुल गांधी वक्तव्यं भर्त्सयन् न्यगादीत् यत् कश्चिदपि कथम् एवं कथयितुं शक्नोति यतः राष्ट्रीय स्वयंसेवक संघः राष्ट्राय समर्पितं विशिष्टं किञ्चित् संघटनम् केन्द्रीय श्रम मन्त्रिणा बण्डारू दत्तात्रेयेणोक्तं यत् वर्तमान प्रशासनेन श्रमिकाणां हिताय यावत् कार्यं सम्पादितं न तावत् 45 वर्षेषु भूतम् आम आदमी पार्टी प्रशासनस्य पूर्वमन्त्रिणः आपत्तिपूर्णां दृश्यसामग्रीम् उद्दिश्य केन्द्रीयमन्त्री रविशङ्करः प्रसादः अभाणीत् यत् अरविन्द केजरीवालस्य नेतृत्वे दिल्ली प्रशासनं जनादेशं विफलयद् वर्तते यतः दलेनानेन साहंकारं भारतीय राजनीतेः सुचितायाः संरक्षणोद्घोषणं न कथमपि परिपाल्यते ओडिशा विधानसभया ह्यः सर्वसम्मतिपुरस्सरं वस्तुसेवाकरसम्बन्धि संविधानसंशोधनविधेयकम् उररीकृतम् मुख्यमन्त्री नवीनपटनायकस्य नेतृत्वे संविधानसंशोधनविधेयकानुमोदनम् अत्रत्य सर्वैर्दलैः विहितम् मिस्रदेशस्य राष्ट्रपतिः अब्दुल फतह अल सीसी भारतस्य त्रिदिवसीय यात्रायां वर्तते यत्र प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना सह असौ आतंकवाद सुरक्षा व्यापारादि क्षेत्रेषु पारस्परिक सहयोगवर्धनार्थं वार्तां विधास्यति मानव संसाधन विकास राज्य मंत्री उपेन्द्र कुशवाहा न्यगादीत् यत् देशस्य शिक्षाया स्तरावनतिर्नूनं चिन्तास्पदम् ह्यः नवदिल्ल्यां राष्ट्रिय शैक्षिकानुसंधान प्रशिक्षण परिषदः स्थापना दिवसावसरे भाषमाणः प्राशासनिक विद्यालयानां दुरवस्था विषयमपि बोधयन्श्च असौ शिक्षायाः स्तरोन्नत्यर्थं संस्तुतवान् विश्वस्य शीर्षनेतृभिः अस्य सप्ताहस्यान्ते चीनदेशे समायोजयिष्यमाणे G20 शिखरसम्मेलने वैश्विकार्थव्यवस्थामभिलक्ष्य वार्ताः विधास्यन्ते यद्यपि शिखरसम्मेलनेऽस्मिन् विविधद्विपक्षीयसमस्याः आतङ्कवादविरोधः दक्षिणचीनसागरविवादविषयश्च प्रामुख्येन चर्चाबिन्दवः सम्भाव्यन्ते वेस्टइंडीज क्रिकेट दलस्य प्राक्तनो नायकः कोर्टनी वाल्शः बांग्लादेशस्य नूतनः कन्दुकक्षेप प्रशिक्षकरूपेण चितः असौ 29 ख्रीष्टाब्दीयां विश्वचषक प्रतियोगितां यावत् बांग्लादेश दलेन सह संयुक्तः स्थास्यति वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् शुभं मङ्गलम्